अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवभूहताशेषावत्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदां तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद्वेदान्तदीपे द्वितीयोऽध्यायः विरोधाध्यायः। तत्र तृतीयः पादः तर्कपादः। तत्र षष्ठम् अधिकरणम् एकस्मिन्नसम्भवाधिकरणम् आर्हत अभ्युपगत अनेकान्तवादस्य जैनमतस्य निरासः। तदत्र पारायणमपि अवसितं। किञ्चित् अस्य पूर्वपक्षस्य भागः अपि आलोकितः आसीत्। जैनमितं मतम् इदं युक्तिमद्वा न वा इति संशयः। युक्तिमत् इति पूर्वः पक्षः। यतोहि एते जगतः भिन्नाभिन्नत्वादिरूपेण एकम् अन्तं नाङ्गीकुर्वन्ति। घटपटादयः सर्वेपि सत् अपि न सत् असत् सदसदपि न सदा सतः अपि भिन्नम् असतः अपि भिन्नम् उभयात्मकमपि न अनुभयात्मकम्। एवं रूपेण सप्तभङ्गीनयस्य आधारेण इदं मतम् अनेकान्तवादं निरूपयति। यतोहि जगतीतले विद्यमानं किमपि वस्तु नित्यमपि न अनित्यमपि न सदपि न असदपि न भिन्नमपि न अभिन्नमपि न। एकदा भिन्नमिति वदामः परन्तु तदेव अभिन्नमपि भवति। सत् इति वदामः तदेव किञ्चित् कालानन्तरम् असत् भवति। सत् इति उक्त्वा गच्छामः, स्वीकरणात् प्रागेव तत् भिन्नं भवति, तत् असत् भवति, अविद्यमानं भवति। अतः जीव अजीवरूपेण चिदचिदात्मकरूपेण इत्यर्थः। यः अयं प्रपञ्चः भोक्तृभोग्यरूपेण अस्माभिः सर्वैः अपि गृह्यमाणः वर्तते, तत्तादृशः जगतः अनैकान्त्यमेव। कुतः इति चेत् षड्द्रव्यतात्पर्यात्मना अवस्थितत्वात्। षड्द्रव्यतात्पर्यं सत्त्वासत्त्वं नित्यानित्यं भिन्नाभिन्नं। सत्त्वम् असत्त्वमपि न, नित्यम् अनित्यमपि न, भिन्नम् अभिन्नम् इत्येवं रूपेण भवति। अतः तस्य तात्पर्यरूपेण इदम् एकम् अन्तं न प्राप्नोति। घटः तस्य कृते एकः अन्तः नास्ति। सदित्यपि न असदित्यपि न नित्यमित्यपि न अनित्यमित्यपि न भिन्नमित्यपि न अभिन्नमित्यपि न। भिन्नाभिन्नत्वमपि अस्ति, नित्यानित्यत्वमपि अस्ति, एवञ्च तस्मिन् सत्त्वासत्त्वमपि वर्तते। अतः षड्द्रव्यतात्पर्यात्मना अवस्थितत्वात् अस्य जगतः अनैकान्त्यम्, एकान्त्यं नास्ति। कृत्स्नस्य जगतः द्रव्यात्मना सत्त्वैकत्वनित्यत्वानि उपपन्नानि। द्रव्यात्मना तत् जगत् सत्यं। द्रव्यात्मना जगत् एतत् एकं। द्रव्यात्मना इदं जगत् नित्यं।
तदेव पर्यायात्मना च विपरीतानि नाम असत्वरूपेण अनित्यत्वरूपेण एवञ्च अनेकत्वरूपेण तत् विपरीतं भवति, अद्रव्यरूपं भवति। द्रव्यम् इत्येवं रूपेण वदामः, परन्तु द्रव्यमिति चेत् अस्ति इत्यर्थः। तर्हि अद्रव्यमिति चेत् तत् आगच्छति गच्छति, रूपम् उत्पद्यते नश्यति च। एवम् आगत्य गच्छति तर्हि गुणं भवति, गुणो नाम गौणो भवति इत्यर्थः। द्रव्यम् इति चिन्तयामः, परन्तु तदेव गौणतां प्राप्नोति। अतः विपरीतान्यपि भवति। द्रव्यात्मना सत्व असत्व नित्यत्वानि तत्पर्यायात्मना अद्रव्यात्मना पश्यामः चेत् तदानीम् असत्वम् अनेकम् एवञ्च नित्यम् इत्येवं रूपेण च भवति। अनित्यत्वानि सत्व एकत्व नित्यत्वानि सत्व एकत्व अनित्यत्वानि इत्येवं रूपेण विपरीतानि भवन्ति। पर्यायाश्च घटत्व पटत्वाद्यवस्थाविशेषाः। तदेव घटत्वं पटत्वम् इत्येवं रूपेण पश्यामः चेत् तत् नित्यरूपेण भवति, जातिरूपेण भवति। द्रव्यस्वरूपस्य तस्य घटत्वस्य एकत्वात् पटत्वस्य एकत्वात् एकत्वरूपेण भवति। तदेव द्रव्यरूपेण पश्यामः चेत् तदानीं घटाः अनेकाः पटाः अनेकाः। अतः घटः एकः उत अनेकः यत् घटः घटत्वेन एकः, घटः व्यक्तिशः द्रव्यात्मना अनेकः। अतः एकत्वोऽपि अस्ति घटे, अनेकत्वमपि वर्तते। अतः एको घटः इत्यपि वक्तुं न शक्यते, अनेको घटः इत्यपि वक्तुं न शक्यते, इत्यपि वक्तुं न शक्यते। द्रव्यस्वरूपस्य एकत्वात् स्थिरत्वात् सद्बुद्धिबोध्यत्वात् तेन रूपेण एकत्वादियुक्तं। द्रव्यरूपम् इति पश्यामः, द्रव्यम् इति पश्यामः चेत् तदेकं स्थिरं सद्बुद्धिबोध्यं, सत् सत्त्वेन रूपेण वर्तते इत्येवं रूपेण बुद्ध्या बोध्यं भवति, अवगतं भवति। तेन रूपेण तदानीं तस्मिन् एकत्वं नित्यत्वं सत्त्वं योग्यं भवति। पर्यायशब्दाभिधेय अवस्थाविशेषाणाम् अनेकत्वात् सः घटः एव द्रव्यमेव एकं स्थिरं सद्बुद्धियोग्यं, तद्द्रव्यमेव अनेकम् अस्थिरम् असद्बुद्धियोग्यञ्च। द्रव्यमेव द्रव्यमेव अनेकमपि भवति घटात्मना। एवं घटात्मना तत् अस्थिरं, तदेव घटत्वेन एकं घटत्वेन स्थिरं च। घटरूपव्यक्त्या तत् अनेकं भवति, एवञ्च अस्थिरं भवति, एवञ्च असद्बुद्धियोग्यम्। अस्थिरम् इत्यागतं चेत् तदानीम् असत् अविद्यमानं भवति। किञ्चित् कालं भवति घटः, अनन्तरं तु नश्यति। किञ्चित् कालमिति किं क्षणमेकं भवति, अनन्तरं तु न भवत्येव। अतः अन्यरूपम् आप्नोति। तत् पूर्वघटरूपेण तत् तत्र स्थिरं भवितुं नार्हति। तेन रूपेण असत्व अनित्यत्व नानात्वानि यत् अनेकत्वम् अस्थिरत्वम् असद्बुद्धिबोध्यत्वं च भवति। तदानीं तु अनेकत्वात् अस्थिरत्वात् असद्बुद्धियोग्यत्वात् तत्र अस्थिरमिति चेत् असत् इत्यभूत्, अनेकम् इत्युक्तम् अतः अनित्यम् इत्यभूत्, असद्बुद्धियोग्यम् इत्यभूत्, नाना इत्यभूत्, अनेकम् इत्यभूत् अतः नाना इत्येवं रूपेण भवति। असत् इत्यभूत् अतः असत्त्वम् इत्याकारकं तत् बुद्ध्या युक्तं भवति। असत्त्वनित्यत्व नानात्वानि तस्मिन् विपरीतरूपेण भवन्ति। अतः प्रतीतिव्यवस्थाप्यत्वात् सर्वस्य वस्तुनः प्रतीतिव्यवस्थाप्यत्वात्, प्रतीत्या तु ज्ञायते, ज्ञानं तु भवति। प्रतीतिः नाम ज्ञानं, ज्ञानव्यवस्थाप्यत्वात् सर्वमपि उभयप्रकारं भवति। यतः उभयं
सदसद्रूपं स्थिरास्थिररूपम् एकत्वनानात्वरूपम्। अतः पदार्थस्य कृते वस्तुनः कृते जगतः एकान्तो नास्ति, ऐकान्त्यं नास्ति, अनैकान्त्यमेव। अतः उभयस्वरूपमेव एकस्वरूपं न। अतः उभयप्रकारप्रतीतेः उभयम् उपपन्नम्। राद्धान्तस्तु एकस्य अस्तित्वनास्तित्वादिभिः अनैकान्तिकत्वम् अयुक्तम्। एकस्य अनैकान्त्यं न युक्तम्। अनैकान्त्यं कथमुच्यते? अस्तित्वनास्तित्वाभ्याम् उच्यते। तो अस्तित्वनास्तित्व आधारेण, स्थिरत्व अस्थिरत्व आधारेण, एकत्व नानात्व आधारेण उभयात्मकम् इत्येवं रूपेण उच्यते। एकान्त्यं नास्ति, अनैकान्त्यम् इत्येवं रूपेण उच्यते। तत् अनैकान्त्यं न युक्तम्। कुतः चेत् एकस्मिन्नेव वस्तुनि अस्तित्वं नास्तित्वम् उभयमपि सम्भवति। उभयमपि कथं भवति चेत् कालभेदात् भवति। इदानीं घटः अस्ति, अतः अस्तित्वं तस्मिन्। दिनद्वयानन्तरं कश्चित् आगत्य तत् घटं दण्डेन ताडयति, त्रुटितं भवति, ध्वस्तं भवति, तदनन्तरं घटः नास्ति। किम् अद्य घटः नास्ति इत्येवं रूपेण प्रतीतिरभूद्वा? न। यतोहि पुरतः कम्बुग्रीवादिमद् व्यक्तिः परिदृश्यमानः वर्तते। परिदृश्यमानत्वात् सः घटः अस्ति। दिनद्वयानन्तरं ध्वस्तः घटः, अतः नास्ति। अतः कालभेदेन एकस्मिन्नेव वस्तुनि अस्तित्वनास्तित्वे सम्भवतः। कालभेदेन एकस्मिन्नेव वस्तुनि नित्यत्वानित्यत्वे सम्भवतः। कालभेदेन एकस्मिन्नेव वस्तुनि स्थिरत्व अस्थिरत्वं तदपि सम्भवति। सूक्ष्मरूपेण प्रकृतिः सत्, स्थूलरूपेण प्रकृतिः असत्, अस्थिरं। घटादिरूपेण अस्थिरं, मूलप्रकृतिरूपेण सुस्थिरम्। अतः स्थिरत्वास्थिरत्वे अपि एकस्यैव वस्तुनः सम्भवति। तत् कालभेदेन, देशभेदेन, स्थलभेदेन यदि वयम् अङ्गीकुर्मः तदानीं तत्तादृशः विरोधः परिहर्तुं शक्यः। एकस्मिन् वस्तुनि अस्तित्वनास्तित्वादेः विरुद्धस्य छायातपवत् युगपत् असम्भवात्। एकस्मिन्नेव वस्तुनि विरुद्धयोः, विरुद्धस्य अस्तित्वनास्तित्वादेः युगपत् असम्भवात् न भवति इति वदति। अस्तित्वं नास्तित्वम् उभयमपि युगपत् विरुद्धस्य कथं छायातपवत् असम्भवात्। अथा वदति अस्तित्वनास्तित्वादिभिः अनैकान्त्यम् अनुयुक्तं। कथं? द्रव्यस्य तद्विशेषणभूतपर्यायस्य इत्थं शब्दाभिधेय अवस्थाविशेषस्य च इदमित्थम् इति प्रतीतेः प्रकारप्रकारितया पृथक् पदार्थत्वात् न एकस्मिन् विरुद्धप्रकारभूतसत्त्वासत्त्वरूपधर्मसमावेशः युगपत् सम्भवति। युगपत् एकस्मिन्नेव समये धर्मसमावेशः। कीदृशः धर्मसमावेशः? विरुद्धधर्मसमावेशः। कोऽयं विरुद्धधर्मः इति चेत् सत्त्वासत्त्वरूपः विरुद्धधर्मः। सत्त्वासत्त्वरूपधर्मसमावेशः युगपत् एकस्मिन् न सम्भवति।
कुतः इदम् इत्थम् इति प्रतीतेः इदम् इत्थं घटः अयं कम्बुग्रीवादिमद्व्यक्तिरूपेण विद्यमानः जलं सन्धार्य विद्यमानः इति विभिन्नप्रकारैः सः घटः अस्मत्कृते आलोकनपुरस्सरं गृह्यमाणः वर्तते तद्रूपविशिष्टरूपेण रक्तोऽयं घटः इत्यादि वर्णविशिष्टवेषेणापि सः प्रतीयमानः वर्तते। अतः स्पष्टयन्ति द्रव्यस्य तद्विशेषणभूतपर्यायस्य इत्थं शब्दाभिधेय अवस्थाविशेषस्य रक्तोऽयं घटः जलेन पूर्णः तदानीं सविशेषणं तत् वस्तु स्पष्टरूपेण प्रतीयमानं भवति। इदम् इत्थम् एतत् प्रकारकम् इति रक्तरूपवर्णप्रकारकः अयं जलेन पूर्णः कम्बुग्रीवादिमद्व्यक्तिविशेषः इति प्रकारप्रकारितया पृथक् पदार्थत्वेन रूपेण भूतले घटः इति भूतलापेक्षया भिन्नरूपेण एवञ्च परितः विद्यमान मनुष्यादि विविधद्रव्यापेक्षया भिन्नरूपेणापि प्रतीयमानः अयं रक्तो घटः जलपरिपूर्णः रक्तो घटः। अतः स्पष्टयति प्रकारप्रकारितया पृथक् पदार्थत्वात् भिन्नपदार्थत्वात् न एकस्मिन्नेव तस्मिन् विरुद्धधर्मः न भवति युगपद् न भवति। कोऽयं विरुद्धधर्मः सत्त्वासत्त्वरूपः विरुद्धधर्मः युगपत् एकस्मिन् न सम्भवति। अतः स्पष्टयति न एकस्मिन् प्रकारभूतसत्त्वासत्त्वरूपधर्मसमावेशः युगपत् सम्भवति। उत्पत्तिविनाशाख्य परिणामविशेषास्पदत्वं च नित्यद्रव्यस्य अनित्यत्वं तद्विपरीतं च नित्यत्वम्। नित्यत्वं नाम किम् अनित्यत्वं नाम किम् तत्तु अस्माभिः आलोकनीयम्। यस्य कृते परिणामो वर्तते कोऽयं परिणामः उत्पत्तिविनाशरूपपरिणामः वर्तते। उत्पत्तिविनाशरूपपरिणामविशेषस्य कृते योऽयम् आस्पदः आश्रयः सः अनित्यः। मदीयम् इदं पाञ्चभौतिकं देहरूपेण परिदृश्यमानम् अस्य कृते उत्पत्तिरपि अस्ति विनाशोऽपि अस्ति। अतः उत्पत्तिविनाशशाली अयं देहः उत्पत्तिविनाशयोः अयम् आस्पदरूपेण विद्यमानः अतः अयं देहः अनित्यः। इदं पुस्तकम् अनित्यम् इदं मोबैल् यन्त्रम् अनित्यं गणकयन्त्रम् अनित्यम्। यस्य उत्पत्तिविनाशरूप परिणाम आस्पदत्वं नास्ति सः नित्यः। उत्पत्तिरपि नास्ति विनाशोऽपि नास्ति कस्य कृते योऽयं शरीरे जीवात्मरूपेण वर्तते तत्कृते न उत्पत्तिः न विनाशः। उत्पत्तिविनाशरूप आस्पदद्वयरूप परिणामः एतस्मिन् जीवात्मनि नास्ति अतः अयं जीवात्मा नित्यः। उत्पत्तिविनाशरूप आस्पदस्य कृते आश्रयाय अयं देहः अतः अयम् अनित्यः। देहो अनित्यः आत्मा तु नित्यः। अतः परिणामविशेषशाली अनित्यः परिणामास्पदत्वरहितः यो वर्तते सः एव नित्यः। एतद्धर्मद्वयम् एकस्मिन् आत्मनि अथवा एकस्मिन् देहे कथं सम्भवति? युगपत् कथमपि एकस्मिन्नेतस्मिन् देहे
तत्तादृशः धर्मविशेषः न सम्भवति। भवता साधनीयः चेत् कालभेदेन साधनीयः। एतस्मिन् देहे अनित्यत्वमपि अस्ति, नित्यत्वमपि अस्ति। एतस्मिन् आत्मनि अनित्यत्वमपि अस्ति, नित्यत्वमपि अस्ति। देहेन सह भवति चेत् नष्टो भवति, अतः अनित्यः। देहेन सह नास्ति चेत् एतद् देहप्रवेशात् बहिर्निर्गच्छति चेत् अनन्तरं नित्यः इति भिन्नकालमुपादाय भिन्नदेशं वा किमपि उपादाय विरुद्धधर्मयोः द्वयोः अपि अध्यासः साध्यः। युगपत्तु न सम्भवत्येव। युगपत् एकस्मिन् न सम्भवति इति अस्ति चेत् तत् विरुद्धधर्मवत् इति कथं वक्तुं शक्यते? उभयम् इति कथं वक्तुं शक्यते? युगपत् सम्भवति इति तेन उक्तं वा? युगपत् सम्भवति तेन युगपत् इति नोक्तं। युगपत् इत्याकारकं स्वरूपं विहाय उभयमपि एकस्मिन् सम्भवति इत्युक्तं। तत् कालभेदेन उपादाय उक्तं। परन्तु सिद्धान्तिनः प्रश्नं कुर्वन्ति, किं भोः एतदुभयमपि किं युगपत् सम्भवति? यदि युगपत् सम्भवति तर्हि उभयमिति वदतु। युगपत् न सम्भवति चेत् कथम् उभयमिति वक्ति? कथं सत्त्वासत्त्वरूपमिति वक्ति? कथं भिन्नाभिन्नरूपमिति वक्ति इति सिद्धान्तिनाम् आशयः। युगपत् सम्भवति चेत् वक्तुं शक्यते। अतः स्पष्टयन्ति, इदं भिन्नाभिन्नरूपं स्वरूपं वस्तुनः स्वरूपं जगतः स्वरूपं सत्त्वासत्त्वरूपत्वं जगतः स्वरूपमिति वदति खलु। तत् सत्त्वासत्त्वरूपत्वं जगतः स्वरूपम् इति तु न भवितुमर्हति। युगपत् तादृशधर्मद्वयस्य जगतीतले असम्भवात्। अतः स्पष्टयन्ति, तत् एकस्मिन् कथं समवैति? विरोधिधर्माश्रयत्वं च भिन्नत्वं तद्विपरीतं च अभिन्नत्वं। सः भिन्नः इति कदा भवति? विरोधिधर्म आश्रयः वर्तते चेत्। मयि घटत्वं धर्मः एतस्मिन् घटत्वं धर्मः, मयि मनुष्यत्वं धर्मः। अतः मनुष्यधर्माश्रयः अहम्, एवञ्च घटधर्माश्रयः सः घटः कम्बुग्रीवादिवद्व्यक्तिः। अतः भेदः। यदि भेदः आगतः तर्हि अभेदः कथं भवति आवयोः? यतोहि घटत्वं तत्र अस्ति, मनुष्यत्वम् अत्र वर्तते। अतः विरुद्धधर्माश्रययोः विरोधिधर्माश्रयत्वं च भिन्नत्वं तद्विपरीतं च अभिन्नत्वं। कथं वा तस्मिन् भिन्नत्वम् अभिन्नत्वम् इति उभयमपि सम्भवति? सम्भवति चेदपि कालभेदेन युगपत्तु न सम्भवत्येव। यथा अश्वत्वमहिषत्वयोः युगपदेकस्मिन् न सम्भवः, तदेव उक्तं। मनुष्यत्वघटत्वयोः युगपत् एकस्मिन् न सम्भवः। अश्वत्वं मनुष्यत्वं कथं भवितुमर्हति? अश्वत्वमश्वे मनुष्यत्वं मनुष्ये युगपत् सम्भवति इति तु एकस्मिन् कथमपि नैव भवति। अतः विरुद्धधर्माश्रयत्वं भिन्नत्वं तद्विपरीतं विरुद्धधर्माश्रयत्वरहितत्वम् अभिन्नत्वम्। अतः तदुभयमपि युगपत् कथमपि भवितुमर्हति। न तु एकेन प्रदेशेन उभयाश्रयत्वं। एकस्य पृथिवीद्रव्यस्य घटत्वं शरावत्वं च भवति खलु। एकस्मिन्नेव पृथिवीद्रव्ये घटत्वं शरावत्वं भवति, प्रदेशभेदेन भवति। पृथिवीद्रव्यमेव, पृथिवीद्रव्यम् अत्र एतस्मिन् देशे शरावः, अत्र एतस्मिन् देशे घटः। एकस्मिन्नेव द्रव्ये विरुद्धधर्माश्रयत्वं, परन्तु प्रदेशभेदेन। द्रव्यमेकमेव, घटत्वं शरावत्वमिति। द्रव्यमेकमेव मनुष्यः इति, एकस्मिन् ब्राह्मणत्वम् अपरस्मिन् वैश्यत्वं, प्रदेशभेदेन। अतः विरुद्धधर्माश्रयत्वं
प्रदेशभेदेन भवति। युगपत्तु विरुद्धधर्माश्रयत्वं भवितुं नार्हति। यथा एकस्य देवदत्तस्य उत्पत्तिविनाशयोगित्वं देवदत्तस्य कथं भवति? भवति उत्पत्तिविनाशयोगित्वं कालभेदेन। एतस्मिन् अवस्थायां बाल्ये वयसि उत्पत्तिः, शिश्वावस्थायां वार्धक्य अवस्था, अंतिम चरम अवस्था विशेषः, तदानीं तो विनाशः। नहि एतावता वस्तुतो द्व्यात्मकत्वम्। एतावता वस्तु सर्वमपि द्व्यात्मकं, भिन्नाभिन्नरूपं, नित्यानित्यरूपं, द्रव्याद्रव्यरूपम् इत्यादि रूपेण कथं वक्तुं शक्यते? अतः एतावता वस्तुनः द्व्यात्मकत्वं न सम्भवति। अपि तु तर्हि किं वक्तव्यम् एतत् कृते चेत् परिणामशक्तिमत् इति वक्तुं शक्यते। निखिलं जगत् परिणामशक्तिवत् परिणामं प्राप्नोति, भिन्नभिन्न अवस्थां प्राप्नोति इत्यर्थः। भिन्नभिन्न अवस्थां प्राप्नोति इत्यनेन तस्य कृते द्व्यात्मकम् इत्येवं रूपेण उपपादनं योग्यं न भवति। अतः जैनमतं न युक्तिमत्। सूत्रार्थस्तु नैकस्मिन् असम्भवात्। न जैनमतं युक्तं कुतः एकस्मिन् वस्तुनि उत्तरीत्या युगपत् विरुद्ध धर्म समावेश असंभवात्। युगपत् एकस्मिन् तस्मिन् विरुद्धयोः द्वयोः धर्मयोः समावेशः न भवति। अतः धर्मसमावेशो भवति, विरुद्धधर्मसमावेशः, परन्तु युगपत् न भवति। देशभेदेन कालभेदेन वा सम्भवति। कुतः एकस्मिन् वस्तुनि उक्तरीत्या विरुद्धधर्मसमावेश असम्भवात्। अतः सूत्रविरुद्धं वेदान्तवादिभिरपि अतः सूत्रविरुद्धम् इदं वेदाभेदमतं यद्वर्तते वेदाभेदाश्रयत्वम् इत्याकारकम् अस्माभिः वेदान्तिभिः अपि कदापि न आश्रयणीयम्। एवञ्च आत्मा कार्त्स्न्यम् अपरमपि एकं वस्तुतत्वविरुद्धं व्यवहारादिकं जैनमते अस्ति। किमिति? आत्मा एवं आत्मा कार्त्स्न्यञ्च न अनुपपन्ति। कार्त्स्न्यञ्च अनुपपन्नम्। आत्मा शरीर पूर्णव्यापी इत्येवं रूपेण उपपद्यते। नाम यथा घटपटादीनां कृते परिमाणं भवति तथा एषः आत्मा जीवः न अणुपरिमाणः अपि तु तत्तच्छरीरपरिमाणः इत्येवं रूपेण तैः अङ्गीक्रियते। नाम गजशरीरे सम्पूर्णं गजं व्याप्य तिष्ठति गजात्मा। मम शरीरे मदीयं शरीरं सम्पूर्णं व्याप्य तिष्ठति। अतः मच्छरीरे मदाकारः जीवः, गजशरीरे गजाकारः जीवः, भवच्छरीरे भवदाकारः जीवः। एवं पिपीलिकाशरीरे पिपीलिकाकारः जीवः। तत् किमर्थं वदन्ति इति चेत् अहं जीवः, मदीये शरीरे अहमस्मि, मत्कृते पादे या कापि वेदना भवति चेत् अहं ज्ञास्यामि। यदि जीवः अणुपरिमाणः, सः
हृद्देशे तिष्ठति इत्येवं रूपेण अत्रैव भवति चेत् तत्कृते पादे या वेदना जाता सा कथं ज्ञायते? न ज्ञातुं शक्नोति। परन्तु अहं जानामि पादे क्या कापि वेदना भवति चेत् अहं ज्ञास्यामि। तत् कथं ज्ञास्यामि इति चेत् मम व्याप्तिः पूर्णशरीरे वर्तते, अतः अहं व्याप्य विद्यमानः। अतः मम जीवस्य कृते एतावत् परिमाणवत्वमेव अस्ति। अतः पार्श्वे तस्य शरीरे या कापि वेदना भवति चेत् मत्कृते परिज्ञानं न भवति। अत्र कापि वेदना भवति चेत् तदपि मत्कृते परिज्ञानं न भवति। यदि मत्शरीरे कम्पनादिकं यत्र क्वापि भवति तर्हि अहं ज्ञास्यामि। अतः मदात्मा मत्शरीरव्यापी, गजात्मा गजशरीरव्यापी, पिपीलिकात्मा पिपीलिकाशरीरव्यापी इत्येवं रूपेण ते समाधानं यच्छन्ति। परन्तु वयं वेदान्तिनः जीवः अणुः, अत एव अयम् अणुरूपः जीवः जन्मजन्मान्तरादिषु शरीरात् शरीरान्तरं गच्छति। न केवलं तावदेव अयम् अणुः जीवः नित्यः, अतः एव शरीरवियोगकाले लोकात् लोकान्तरं प्राप्य अन्ततो गत्वा भगवल्लोकम् अधिगच्छति। तत्र दिव्यं शरीरम् अवाप्य भगवतः नित्यकैङ्कर्यं करोति। अतः जीवः अणुः इति वेदान्तिनः वयम् अङ्गीकुर्मः। ते तु जीवः विभुः तत्तत् परिणामः इत्यङ्गीकुर्वन्ति। व्याघ्रशरीरे व्याघ्रपरिणामः आत्मा, शृगालशरीरे शृगालपरिमितः आत्मा। तदानीम् आत्मा अनित्यः इत्येवं रूपेण भवति। यतोहि न अणुः न विभुः, अपि तु किम् इति चेत् मध्यमपरिमाणः इति भवति। मध्यमपरिमाणः इति चेत् तदानीम् अनित्यः भवति। अस्मत्कृते अणुः अयं जीवः हृदये अथवा अत्र क्वापि वर्तते चेदपि पादे विद्यमाना वेदना अपि स्वकीयधर्मभूतज्ञानद्वारा धर्मभूतज्ञानस्य व्याप्त्या सह अधिगच्छति। अतः अयम् आत्मा ज्ञानं प्राप्नोति। कथमिति चेत् धर्मभूतज्ञानद्वारा प्राप्नोति। यतोहि आत्मनः स्वरूपं किं? ज्ञानं स्वरूपं। ज्ञानस्वरूपरूपेण ज्ञानघनरूपेण विद्यमानः जीवः स्वकीयधर्मभूतज्ञानस्य द्वारा एव पादे या कापि वेदना भवति चेदपि अपगच्छति। नाम कोऽर्थः? अयं जीवः तत्र तावदाकाररूपेण व्याप्य न तिष्ठति। अयं जीवः स्वकीयधर्मभूतं यत् ज्ञानं वर्तते तद् ज्ञानव्याप्त्या एव पादे या कापि वेदना भवति चेदपि अवगच्छति। अतः धर्मभूतज्ञानस्यैव व्याप्त्या अवगमनं। ज्ञानेनैव खलु अधिगच्छति सर्वं। ज्ञानं तु तत्र प्राप्य प्रकाशं करोति। हम बोलते भी है ना, वयं वदामः अपि किञ्चित् ज्ञानं प्रसारयतु तदानीमेव अवगम्यते इति वदामः। ज्ञानं प्रसारयतु इति चेत् कोऽर्थः? तत् अवगन्तुं स्वकीयं ज्ञानं सम्प्रेर्य तत्र योजयतु, तदानीम् अवगच्छति। अतः पुरतः विद्यमानः यो कोऽपि घटः भवति तस्यापि परिज्ञानम् अयम् आत्मा स्वकीयधर्मभूतज्ञानं सम्प्रेर्य सम्प्रेष्य प्रापय्य तत्र पूर्णरूपेण स्वकीयं धर्मभूतज्ञानं व्याप्य प्रापय्य प्रकाशं प्राप्नोति। अतः ज्ञानस्य प्राप्य प्रकाशकारित्वम् इत्येवं रूपेण अङ्गीकुर्मः। अतः अस्मत्कृते क्लेशो नास्ति। तेषां कृते तु वस्तु यावद् वर्तते तावदेव व्याप्य ज्ञानम् आत्मा वर्तते इत्येवं रूपेण अङ्गीकृत्य अनित्यत्वम् इत्येवं रूपेण उपपादनीयम् आपतति। अतः एवञ्च आत्मा तत्तच्छरीरव्यापिरूपेण कृत्स्नरूपेण कार्त्स्न्यस्वरूपः इत्येवं रूपेण यदुच्यते तदपि मतं जैनमतं सर्वथा
तिरस्करणीयं न स्वीकार्यम्। अतः स्पष्टयति एवञ्च आत्माकार्त्स्न्यम्। आत्माकार्त्स्न्यम् इत्येतदपि अनुपपन्नं शरीरपरिमाणत्वे हि आत्मनो बृहतः शरीरत्वात् शरीरात् अल्पीयसि शरीर। केवलं तावदेव, अन्यदपि एकम् आक्षेपं दर्शयति। जन्मात् जन्मान्तरं प्राप्नोति। इदानीं मयि अहम् आत्मा कुत्र अस्मि? एतस्मिन् शरीरे अस्मि। एतत् शरीरव्यापी अहमात्मा। तर्हि मत्कृते आगामि जन्मनि पिपीलिकाजन्मप्राप्तिः अस्ति मदीयकर्मानुगुणम् इति चिन्तयामः। तदानीम् एतावत् बृहत् आत्मा तत्र कथं प्रविशति? गजशरीरे वर्तते आत्मा, तत्कृते आगामि जन्म व्याघ्रम् इत्येवं रूपेण भवति। तर्हि व्याघ्रशरीरे गजशरीराकृतिरूपेण विद्यमानस्य आत्मनः कथं प्रवेशो भवति? यदि अणुः आत्मा तदानीम् अत्रापि प्रविशति, गजशरीरेपि प्रवेष्टुमर्हति, पिपीलिकाशरीरेपि प्रवेष्टुमर्हति। यदि कदाचित् ब्याक्टीरिया रूपेण अन्यान्य अणुरूपेण अणुकीटाणुरूपेण जन्म भवति चेदपि तत्र प्रवेशो भवति, भवितुमर्हति। यदि अणुरूपं न मध्यमपरिमाणरूपं तदानीम् अनित्यत्वं न केवलं तावदेव आत्मनः नित्यत्वात् जन्म जन्मान्तरे लघुशरीरे बृहच्छरीरे विद्यमानस्य आत्मनः प्रवेशोऽपि अनुपपन्नः भवति। अतः स्पष्टयति यत् किमिति पश्यन्तु, शरीरपरिमाणत्वे आत्मनः शरीरपरिमाणत्वे हि आत्मनो बृहतः शरीरात् बृहतः अल्पीयसि शरीरे बृहद्रूपेण विद्यमानस्य आत्मनः अल्पीयसि शरीरे पिपीलिकादिशरीरे प्रविशतः अकार्त्स्न्यम् अपरिपूर्णत्वं। न केवलं तावदेव, पिपीलिकाशरीरे अस्ति, तत्कृते आगामि जन्मनि गजशरीरं, तर्हि तत्रापि पूर्णरूपेण प्रवेशो न भवति। पिपीलिकाशरीरे विद्यमानः अल्पः आत्मा सः केवलम् एकस्य पादस्य वा अन्यस्य वा कोणे एकस्मिन् रोमकूपस्य एकस्मिन् स्थाने एव व्याप्तिर्भवति, अन्यत्र व्याप्तिरेव न भवति। आत्मा कार्त्स्नम् इत्येतदपि योग्यं न भवितुमर्हति। अतः अपरिपूर्णरूपेण इव स्थेयं भवति। अपरिपूर्णत्वं प्रसज्यते तदानीम् अल्पपरिमाणत्वात्। कुतः? पूर्वजन्मनि तत्कृते पिपीलिकाशरीरत्वात् अल्पपरिमाणमासीत्। अतः गजपरिमाणशरीरे प्रवेशेपि केवलम् एकस्मिन् कोणे एव अवस्थानं, पूर्णरूपेण व्याप्तिः अपि न भवितुमर्हति। अथवा तच्छरीरे सः आत्मा पुनः व्याप्य वर्धते इति वक्तव्यं। वर्धते इति चेत् तदानीं सामग्रीविशेषादिकं वक्तव्यं। कया सामग्र्या सः वृद्धिं प्राप्नोति इति, तत् सामग्रीविशेषादिसम्बन्धादिकं, तस्य प्रगतिः इत्यादिकं, तस्य आत्मनः पुनः विशेषेण वृद्धिः कियत्कालपरिमितौ भवति इत्यादिकम् एवं रूपेण भिन्नभिन्नविषयादिकमपि निरूपणीयमापतति। अतः आत्मनः तत्तच्छरीरे कार्त्स्न्यरूपेण अवस्थानम् इत्याकारकमपि यत् तेषां जैनानाम् आर्हतानां मतं वर्तते तदपि तिरस्कारार्हम्। न च पर्यायादप्यविरोधो विकारादिभ्यः तथाविध अल्पत्वावस्था योगेनापि अविरोधो न संभवति। घटपटादेरिव विकारतत्प्रयुक्तदोषास्पदत्वप्रसङ्गात्। न तदपि अल्पत्वावस्थायोगेनापि अविरोधः न संभवति। अल्पत्व अवस्थायाम् एकत्र भवति, भूत्वा वृद्धिं प्राप्नोति अथवा ज्ञानादिकं प्राप्नोति इति वदामः कदाचित् चेत् तदपि योग्यं न भवति। कुतः? यदि आत्मनः गजशरीरे गजपरिमाणत्वं
मनुष्यशरीरे मनुष्यपरिमाणत्वं, घटशरीरे घटपरिमाणत्वं, पटशरीरे पटपरिमाणत्वम् इत्यादिवत् एवं पिपीलिकाशरीरे पिपीलिकापरिमाणम् इत्यादिरूपेण उच्यते। तदानीं घटपटादेः यथा विकारः तथा आत्मनः अपि विकारः इति स्यात्। विकारास्पदत्वम् इत्यायाति। एतादृशविकारः अनित्यमेव वक्ति। अतः स्पष्टयति एवमपि अविरोधः न सम्भवति। कुतः? घटपटादेरिव विकार आस्पदत्वं, विकारप्रयुक्तदोषाः अपि भवन्ति। यदि घटः विकारं प्राप्नोति अतः सः अनित्यः। यदि आत्मापि विकारं प्राप्नोति नाम गजशरीरे गजपरिमाणः, पटशरीरे पिपीलिकाशरीरे पिपीलिकापरिमाणः, तर्हि परिणामं प्राप्नोति। परिणामं प्राप्नोति चेत् तदानीं दोषः। कोऽयं दोषः? अनित्यत्वदोषः। अतः आत्मा अनित्यः इत्येवं रूपेण स्यात्। जीवस्य यदा न च पर्यायादपि अविरोधः। कुतः? विकारादिभ्यः। विकारादिदोषस्य तत्र स्पष्टरूपेण सम्भवात्। अन्त्यावस्थितेश्च उभयनित्यत्वादविशेषः। जीवस्य यदन्त्यं परिमाणं मोक्षावस्थं तस्य पश्चात् एकरूपेण न। एवं नास्ति। इदानीं तु एवं भवत्येव विकारास्पदत्वं। यदा मोक्षावस्था भवति तदानीम् एकरूपेण अवस्थानम् इति वदामः चेत् तदेव स्वाभाविकं परिमाणमिति। आत्मनश्च तत्परिमाणस्य च उभयोः नित्यत्वात् पूर्वमपि न शरीरपरिमाणत्वसिद्धिः पूर्वावस्थायां न विशेषः। अतः असङ्गतमेव इदं जैनमतम्। पश्चादेकरूपेण अवस्थिति अवस्थानं तदेव स्वाभाविकं। पूर्वं शरीरादिषु जन्मजन्मान्तरेषु यद्वर्तते तत् स्वाभाविकं नास्ति। तदानीम् आत्मनश्च तत्परिमाणस्य च उभयोः नित्यत्वात्। आत्मापि नित्यः। आत्मनः यत् परिमाणं भवति, गजपरिमाणे गजशरीरे गजपरिमाणं, पिपीलिकाशरीरे पिपीलिकापरिमाणम्, एवञ्च मम शरीरे मत्परिमाणः आत्मा इति। आत्मापि नित्यः, आत्मनः परिमाणमपि नित्यम् इत्येवं रूपेण भवति। तदानीं पूर्वमपि न शरीरपरिमाणत्वसिद्धिः। यदि तस्य कृते उत्पत्तिरेव नासीत्, जन्म नासीत्, शरीरादौ प्रवृत्तिः एव नासीत्, तदानीमपि तस्य कृते किमपि परिमाणमिति वक्तव्यम्। तदानीमपि पुनः परिमाणं नास्ति इत्येव वक्तव्यम्। अथवा पूर्वावस्थायां च न विशेषः। यदा शरीरेण सम्बन्धः एतस्य कृते स्वकीयकर्मभोगार्थं, तदानीं तत् शरीरं प्राप्नोति, तदानीं तत् परिमाणं प्राप्नोति। अग्रिमजन्मनि गजशरीरं प्राप्नोति, ततः तत् परिमाणं प्राप्नोति। तदानीं एषः जीवः अपि नित्यः, जीवस्य परिमाणमपि नित्यम्। एवञ्चेत् जीवस्य शरीरप्रवेशात् पूर्वमपि एकं परिमाणं स्यात् इत्येवं रूपेण भवति। अतः शरीरपरिमाणत्वसिद्धिः पूर्वमपि शरीरपरिमाणत्वसिद्धिः न इति स्यात्। कुतः? पूर्वावस्थायां न विशेषः, तदानीमपि किमपि परिमाणं स्यादेव। यतोहि एकं परिमाणं आत्मापि वर्तते, आत्मनः परिमाणमपि वर्तते, तर्हि तत् परिमाणमपि पूर्वावस्थायां वर्तते इत्येवं रूपेण स्यात्। तदानीं किं परिमाणेन भवति? एवञ्च अनन्तरं किं परिमाणेन भवति? अतः इदं मतं कथमपि असङ्गतमेव भवति। केवलम् आत्मनः नित्यत्वम् उपपादनीयम्। इदानीम् आत्मा नित्यः, आत्मनः परिमाणमपि नित्यम् इति सर्वथा तन्त्रविरुद्धरूपेण
किमपि किमपि अग्रे अग्रे अन्यदन्यत् अनपेक्षितं सर्वमपि योजयन्तः एव गच्छेयुः। अतः तदपि नित्यं तत्परिमाणमपि नित्यम् इत्यादिरूपेण वक्तव्यं भवति। तर्हि शरीरप्रवेशात् प्राक् परिमाणेन सहैव वर्तते इति वक्तव्यं। तदानीं किं परिमाणं? तर्हि अग्रे भवति चेत् तदानीं किं परिमाणेन भवति? अतः जीवः एक एव न गच्छति, तत्परिमाणेन सहैव मोक्षावस्थां प्राप्नोति। तत्परिमाणम् अन्यत् किमपि स्यात्, तत्र विभुरूपेण वा अन्यरूपेण वा वक्तव्यं भवति। अतः एतत् सर्वथा असङ्गतमेव भवति। नाम योग्यसङ्गमनं योग्यं न भवति, युक्तियुक्तं न भवति। अतः इदं जैनमतं कथमपि सप्तभङ्गीनयरूपेण विद्यमानं वस्तुनः सर्वस्यापि पूर्णरूपेण अनैकान्त्यम् उपपादयितुं प्रवृत्तं मतम् असङ्गतं नैकस्मिन् असम्भवात्। एवञ्चात्माकार्त्स्न्यं न च पर्यायादप्यविरोधो विकारादिभ्यः अन्त्यावस्थितेश्चोभयनित्यत्वादविशेषः इति सूत्रचतुष्टयात्मकमिदम् एकस्मिन् असम्भवाधिकरणं सम्पूर्णम्। अग्रे पशुपत्यधिकरणं तदग्रिमे वर्गे आलोकयामः।